Namaskaram. Welcome back to Shloka EL, a channel dedicated to help you chant better and like a pro. Let's continue our learning journey of Shivananda Lahari. In this session, we will be learning Shloka number 61 to Shloka number 70 of Shivananda Lahari. Om Namah Shivaya. Let's get started. Shivananda Lahari, Shloka number 61. Ankolam nija bija santatirayas. Ankolam nija bija santatirayas. Kantopalam suchika. Kantopalam suchika. Ankolam nija bija santatirayas. Kantopalam suchika. Sadhvi naija vibhum lata shitiruham. Sadhvi naija vibhum lata shitiruham. Sindhusaridvallabham. Sindhusaridvallabham. Sadhvi naija vibhum lata shitiruham. Sindhusaridvallabham. Prapnotiha yatha tatha pashupatehe. Prapnotiha yatha tatha pashupatehe. Padarabindadvayam. Padarabindadvayam. Prapnotiha yatha tatha pashupatev padarabindadvayam. Cheto vritti rupetya tishtati sada. Cheto vritti rupetya tishtati sada. Sa bhakti richyuchyate. Sa bhakti rityuchyate. Cheto vritti rupetya tishtati sada. Sa bhakti rityuchyate. Ankolam nija bija santatirayas. Kantopalam suchika. Sadhvi naija vibhum lata shitiruham. Sindhusaridvallabham. Prapnotiha yatha tatha pashupatehe. Padarabindadvayam. Cheto vritti rupetya tishtati sada. Sa bhakti rityuchyate. Shloka number 62. Ananda shrubhi ratanoti pulakam. Ananda shrubhi ratanoti pulakam. Nairmalyatashchadanam. Nairmalyatashchadanam. Ananda shrubhiratanoti pulakam. Nairmalyatashchadanam. Vacha shankha mukhe sthitaischa. Vacha shankha mukhe sthitaischa. Jathara-purtim charitramritaihi. Jathara-purtim charitramritaihi. Vacha shankha mukhe sthitaischa.
जठरा पूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावना रक्षां भवद्भावना रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति भक्तार्भकं रक्षति पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति आनन्दाश्रुभिरातनोति पुलकं नैर्मल्यतश्चादनम् वाचा शङ्खमुखे स्थितैश्च जठरा पूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति श्लोका नंबर 63 मार्गावर्तित पादुका पशुपतेः मार्गावर्तित पादुका पशुपतेः अंगस्य कूर्चायते अंगस्य कूर्चायते मार्गावर्तित पादुका पशुपतेः अंगस्य कूर्चायते गण्डूशाम्बु निषेचनं पुररिपोः गण्डूशाम्बु निषेचनं पुररिपोः दिव्याभिषेकायते दिव्याभिषेकायते गण्डूशाम्बु निषेचनं पुररिपोः दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते नव्योपहारायते किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते भक्तिः किन्न करोत्यहो वनचरो भक्तिः किन्न करोत्यहो वनचरो भक्तावतं सायते भक्तावतं सायते भक्तिः किन्न करोत्यहो वनचरो भक्तावतं सायते मार्गावर्तित पादुका पशुपतेः अंगस्य कूर्चायते गण्डूशाम्बु निषेचनं पुररिपोः दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं
नव्योपहारायते भक्तिः किन्न करोत्यहो वनचरो भक्तावतं सायते. श्लोका नंबर 64. वक्षस्ताडनमन्तकस्य कठिना वक्षस्ताडनमन्तकस्य कठिना पस्मारसम्मर्दनम् पस्मारसम्मर्दनम् वक्षस्ताडनमन्तकस्य कठिना पस्मारसम्मर्दनम् भूभृत्पर्यटनं नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद् कर्मेदं मृदुलस्य तावकपदद् द्वन्द्वस्य किं वोचितम् द्वन्द्वस्य किं वोचितम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य किं वोचितम् मच्चेतो मणिपादुका विहरणम् मच्चेतो मणिपादुका विहरणम् शम्भो सदाङ्गीकुरु शम्भो सदाङ्गीकुरु मच्चेतो मणिपादुका विहरणम् शम्भो सदाङ्गीकुरु वक्षस्ताडनमन्तकस्य कठिना पस्मारसम्मर्दनम् भूभृत्पर्यटनं नमत्सुरशिरः कोटीरसङ्घर्षणम् भूभृत्पर्यटनं नमः सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य किं वोचितम् मच्चेतो मणिपादुका विहरणम् शम्भो सदाङ्गीकुरु. श्लोका नंबर 65. वक्षस्ताडनशङ्कया विचलितो वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः वैवस्वतो निर्जराः वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते नीराजनं कुर्वते कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृताः दृष्ट्वा मुक्तिवधूस्तनोति निभृताः श्लेषं भवानीपते दृष्ट्वा मुक्तिवधूस्तनोति निभृताः श्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनम् यच्चेतस्तव पादपद्मभजनम् तस्येह किं दुर्लभम् तस्येह किं दुर्लभम्
यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिबधूस्तनोति निभृताश्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् श्लोका नंबर 66 क्रीडार्थं सृजसि प्रपञ्चमखिलम् क्रीडार्थं सृजसि प्रपञ्चमखिलम् क्रीडामृगास्ते जनाः क्रीडार्थं सृजसि प्रपञ्चमखिलम् क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् प्रीत्यै भवत्येव तत् यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणम् शम्भो स्वस्य कुतूहलस्य करणम् मच्चेष्टितं निश्चितम् मच्चेष्टितं निश्चितम् शम्भो स्वस्य कुतूहलस्य करणम् मच्चेष्टितं निश्चितम् तस्मान् मामकरक्षणं पशुपते तस्मान् मामकरक्षणं पशुपते कर्तव्यमेव त्वया कर्तव्यमेव त्वया तस्मान् मामकरक्षणं पशुपते कर्तव्यमेव त्वया क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणम् मच्चेष्टितं निश्चितम् तस्मान् मामकरक्षणं पशुपते कर्तव्यमेव त्वया श्लोका नंबर 67 बहुविध परितोषबाष्पपूर स्फुट पुलकाङ्कितचारुभोगभूमिम् बहुविध परितोषबाष्पपूरस् स्फुटपुलकाङ्कितचारुभोगभूमिम् चिरपदफलकाङ्क्षि सेव्यमानाम् चिरपदफलकाङ्क्षि सेव्यमानाम् परमसदाशिवभावनां प्रपद्ये परमसदाशिवभावनां प्रपद्ये बहुविध परितोषबाष्पपूरस् स्फुटपुलकाङ्कितचारुभोगभूमिम् चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिवभावनां
प्रपद्ये. Shloka number 68. अमितमुदमृतं मुहुर्दुहन्तीम् अमितमुदमृतं मुहुर्दुहन्तीम् विमलभवत्पदगोष्ठमावसन्तीम् विमलभवत्पदगोष्ठमावसन्तीम् अमितमुदमृतं मुहुर्दुहन्तीम् विमलभवत्पदगोष्ठमावसन्तीम् सदय पशुपते सुपुण्यपाकाम् सदय पशुपते सुपुण्यपाकाम् मम परिपालय भक्तिधेनुमेकाम् मम परिपालय भक्तिधेनुमेकाम् अमितमुदमृतं मुहुर्दुहन्तीम् विमलभवत्पदगोष्ठमावसन्तीम् सदय पशुपते सुपुण्यपाकाम् मम परिपालय भक्तिधेनुमेकाम्. Shloka number 69. जडता पशुता कलंकिता जडता पशुता कलंकिता कुटिलचरत्वञ्च नास्ति मयि देव कुटिलचरत्वं च नास्ति मयि देव जडता पशुता कलंकिता कुटिलचरत्वञ्च नास्ति मयि देव अस्ति यदि राजमौले अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम् भवदाभरणस्य नास्मि किं पात्रम् जडता पशुता कलंकिता कुटिलचरत्वञ्च नास्ति मयि देव अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम्. Shloka number 70. The last shloka for this video session. Arahasi rahasis swatantra buddhyam Arahasi rahasis swatantra buddhyam Varivasitum sulabha prasannamurtihi Arahasi rahasis swatantra buddhya Varivasitum sulabhav prasannamurtihi Aganita phaladayakaha Aganita phaladayakah prabhurme Aganita phaladayakah prabhurme Jagadadhiko hridi rajashekharosti जगदधिको हृदि राजशेखरोऽस्ति अरहसि रहसि स्वतंत्र बुद्ध्या वरिवसितुं सुलभः प्रसन्नमूर्तिः अगणित फलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति. Om Namah Shivaya. If you pay attention to the details, then you will realize that there is a slight shift in the shloka meter from shloka number 67 onwards. It will take a bit of practice to adjust this tune, but eventually you're going to get it. So this is revision time.
अङ्कोलं निजबीजसन्ततिरयस्कान्तोपलं सूचिका साध्वी नैज विभुं लताक्षितिरुहं सिन्धुः सरिद्वल्लभम् प्राप्नोति ह यथा तथा पशुपतेः पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते आनन्दाश्रुभिरातनोति पुलकम् नैर्मल्यतच्छादनम् वाचा शङ्खमुखे स्थितैश्च जठरा पूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति मार्गावर्तितपादुका पशुपतेः अङ्गस्य कूर्चायते गण्डूशाम्बुनिषेचनं पुररिपोर्दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते भक्तिः किन्न करोत्यहो वनचरो भक्तावतंसायते वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनं नमः सुरशिरः कोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य किं वोचितम् मच्चेतो मणिपादुका विहरणं शम्भो सदाङ्गीकुरु वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृताश्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविधपरितोषबाष्पपूर स्फुटपुलकाङ्कितचारुभोगभूमिम् चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिवभावनां प्रपद्ये अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकां जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौले भवदाभरणस्य
नास्मि किं पात्रम् अर्हसि रहसि स्वतन्त्रबुद्ध्यां वरिवसितुं सुलभः प्रसन्नमूर्तिः अगणितफलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति।